तत्त्वविदो वदन्ति परं प्रधानं पुरुषं तथान्ये विस्फुरते कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। ॐ यं ब्रह्मवरुणेन्द्ररुद्रमरुतः स्तुवन्ति देवैस्तवे वेदे साङ्गपरक्रमोपनिषदे गायन्ति यं सामगां ध्यानावस्थितेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुषासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः। ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे महं भवानी सहितं नमामि। त्वमेव माताश्च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। मया वरदा वेदमाता प्रचोदयन्तां पावमानं द्विजानम् आयुः प्राणं प्रजं पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यमदत्वा व्रजत ब्रह्मलोकं माम्। घनं न जानामि नैव जानामि पूजनं विसर्जनं न जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। यस्य स्मृत्या जनामोक्त्या तपोयज्ञादिषु न्यूनं सम्पूर्णतं याति सद्यवन्दे तमोचितं प्रमादात् कुर्वतं कर्म प्रत्यवेताध्वरेषु यत् स्मरणादेव तद्विष्णो सम्पूर्णं स्यादिति श्रुतिः सम्पूर्णं स्यादिति श्रुतिः। साष्टांग नमस्कारः। ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाख्यशिरोर्भावे सहस्रनाम्ने पुरुषाय सरस्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे। ॐ स्वस्ति प्रजाभ्यं परिपालयन्तां न्यायेन मार्गेण महीर्महीषं गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयम् सर्वे भद्राणि पश्यन्ति मा कश्चित् दुःखमाप्नुयात् सुधामेन सह प्रज्ञां विद्यां